श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं एकचत्वारिंशः सर्गः। दक्षिण दिक् स्थ तत्तत् प्रदेश विशेषान् निर्दिशन् सुग्रीवः सीतान्वेषणाय हनुमन् नीलाङ्गददीन् मासावधिं विदाय प्रेषयति। ततः प्रस्ताप्य सुग्रीवस्तन्महत्वानरं बलं दक्षिणां प्रेषयामास वानरानभि लक्षितान् नीलमग्निर्सुतं चैव हनुमन्तं च वानरं पितामहसुतं चैव जाम्बवन्तं महौजसं सुगोत्रं च शरारिं च शरगुल्मं तथैव च गजं गवाक्षं गवयं सुषेणं वृषभं तथा मैन्द च द्विविधं चैव सुषेणं मन्दमादनम् उल्कामुखमनङ्गं च उताशनसुतावुभौ अङ्गद प्रमुखान् वीरान् वीरः कपिगणेश्वरः वेगविक्रमसम्पन्नान् सन्धिदेशविशेषवित् तेषामग्रि अग्रेसरं चैव बृहद्बलमथाङ्गदं विदाय हरिवीराणाम् आदिशद् दक्षिणं दिशं ये केचन समुद्देशात् तस्यां दिशि सुदुर्गमाः कपीश कपिमुख्यानां स तेषां समुदाहरत् सहस्रशिरसं विन्द्यं नानाद्रुमलतायुतं नर्मदां च नदीं रम्यां महोरगनिषेवितां ततो गोदावरीं रम्यां कृष्णवेणीं महानदीं वरदां च महाभागां महोरगनिषेवितां मेखलानु नुत्कलांश्चैव दशार्णनगरान्मयी नगराण्यपि आब्रवन्तीमवन्तीं च सर्वमेवानुपश्यत विदर्भान् दृष्टिकांश्चैव रम्यान् माहिषकानपि तथा मत्स्यकलिङ्गाश कौशिकाश समन्ततः अन्वीक्ष्य दण्डकारण्यं सपर्वत नदीगुहं नदीं गोदावरीं चैव सर्वमेवानुपश्यत तथैवान्दाश्च पुङ्गाश्च चोलान् पाण्ड्याश्च केरलान् अयोमुखश्च गन्तव्यः पर्वतो धातुमण्डितः विचित्रशिखरश्रीमान् श्रीमद् श्रीमान् चित्रपुष्पितकाननः सचन्दन वनोद्येशो मार्गितव्यो महागिरिः ततस्तामापगां दिव्यां प्रसन्नसलिलाशयां तत्र द्रक्ष्यत कावेरीं विहृतां मत्यसरोगणैः तस्यासीनां नगस्त्याग्रे मलयस्य महोजसः द्रक्ष्यतादित्यसङ्काशम् अगस्त्यमृषिमसत्तमं ततस्तेनाप्यनुज्ञाताः प्रसन्नेन महात्मना ताम्रपर्णिं ग्राहजुष्टां तरिष्यत मध्यानदीम् मद्रानदीं सा चन्दनवनैश्चित्रैः प्रच्छन्नदीपवारिणी कान्तेव युवती कान्तं समुद्रमवगाहते ततो हेममयं दिव्यं मुक्तामणिविभूषितं युक्तं कवाटं पाण्ड्यानां गता द्रक्ष्यत वानराः ततः समुद्रमासाद्य सम्प्रदार्य निश्चयम् निश्चयम् अगस्त्येनान्तरे तत्र सागरे विनिवेशितः चित्रसानुगः श्रीमान् महेन्द्रपर्वतोत्तमः जातरूपमयः श्रीमान् अवगाढो
महार्णवम् नानाविधैर्नगैः पुल्लैर्लताभिश्चोपशोभितम् देवर्षियक्षपरवरैरप्सरोभिश्च शोभितम् सिद्धचारणसङ्गैश्च प्रकीर्णं सुमनोरमम् तमुषैति सहस्राक्षः सदा पर्वसु पर्वसु दीपस्तस्यापरे पारे शतयोजन विस्तृतः अगम्यो मानुषैर्दीप्तस्तस्तं मार्गद्वं समन्ततः तत्र सर्वात्मना सीता मार्गयित्वा मार्गितव्या विशेषतः स हि देशस्तु वध्यस्य रावणस्य दुरात्मनः राक्षसाधिपतेर्वासः सहस्राक्षसमद्रुतेः समद्युतेः दक्षिणस्य समुद्रस्य मध्ये तस्य च तु राक्षसी अङ्गारकेति विख्याता छाया माक्षिप्य भोजनी एवं निःसंशयात् कृत्वा संशयान् नष्ट संशयाः मृगयध्वं नरेन्द्रस्य पत्नीमति मतित तेजसः तमतिक्रम्य लक्ष्मीवान् समुद्रे शतयोजने गिरिः पुष्पितको नाम सिद्धचारणसेवितः चन्द्रसूर्यशुसङ्काशः सागराम्बुसमाश्रयः व्राजते विपुलैः शृङ्गैर् अम्बरं विलिखन्निव तस्यैकं काञ्चनं शृङ्गं सेवतेयं दिवाकरः श्वेतं राजतमेकं च सेवतेयन्निशाकरः न तं कृतघ्ना पश्यन्ति न नृशांसा न नास्तिकाः प्रणम्य शिरसा शैलं तं विमार्गतवानराः तमतिक्रम्य दुर्दर्शं सूर्यवान्नाभपर्नामपर्वतः अध्वना दुर्विगाहेन योजनानि चतुर्दश ततस्तम् अप्यतिक्रम्य वैद्युतो नाम पर्वतः सर्वकामफलैर्वृक्षैः सर्वकालमनोहरैः तत्र भुक्त्वा वराहाणि मूलानि च फलानि च मधूनि पीत्वा जुष्टानि परं गच्छत वानराः तत्र नेत्रमनः क्रान्तः कुञ्जरो नाम पर्वतः अगस्त्य भवनं यत्र निर्मितं विश्वकर्मणा तत्र योजन विस्तारं मुच्छ्रितं दशयोजनं शरणं काञ्चनं दिव्यं नानारत्न विभूषितं तत्र भोगवती नाम सर्पानामालयः पुरी विशालरत्या दुर्दशा सर्वतः परिरक्षिता रक्षिता पन्नगैर्घोरैस्तीक्ष्णदंष्ट्रैर्महाविषैः तत्पराजो महागोरो यस्यां वसति वासुकिः निर्याय मार्गितव्या च सा च भोगवती पुरी तत्र चानन्तरोद्येशो देशा ये केचन समावृताः तञ्च देशमतिक्रम्य महानृशबसं स्थितिः सर्वरत्नमयः श्रीमान् ऋषभो नाम पर्वतः गोशीषकं पद्मकं च हरिश्यामं च चन्दनं दिव्यमुत्पद्यते यत्र तच्चैवाग्निसमप्रभं न तु तच्छन्दनं दृष्ट्वा स्प्रष्टव्यं तु कदाचन रोहिता नाम गन्धर्वा गोरं रक्षन्ति तद्वनं तत्र गन्धर्वपतय पञ्चसूर्य समप्रभाः शैलूषोगा ग्रामनीषः शुको बभ्रुस्ततैव च रविसोमाग्निवपुषां निवासः पुण्यकर्मणाम् अन्ये अन्ते पृथिव्या दुर्दशास्ततः स्वर्गजितस्थिताः ततः परं नव सेव्य पितृलोकः सदा सुदारुणः राजधानी समस्यैषा कष्टेन तमसावृता एतावदेव
युष्माभिर्वीरवानर पुङ्गवाः शक्यं चिते विचेतुं गन्तुं वा नातो गमिमतां गतिः गतिमतां गतिः सर्वमेतत् समालोक्य यच्छान् यदति दृश्यते यदपि दृश्यते गतिं विदित्वा वैदेह्य सन्निवर्तितुमर्हत यश्च मासान् निवृत्तोऽग्रे दृष्ट्वा सीतेति वक्ष्यति यत्तुल्यं विभवो भोगा सुखं च विहरिष्यति ततः प्रियतरो नास्ति मम प्राणद्विशेषतः कृतापराधो बहुशो मम बन्धुर्भविष्यति अमितबलपराक्रमा भवन्तो विपुलगुणेषु कुलेषु च प्रसूताः मनुजपतिसुतां यथा लभध्वं तदधिगुणं पुरुषार्थमारभध्वम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे एकचत्वारिंशः सर्गः।